शाङ्कुलम् पुरुषेतम् सर्वम् यद्भूतम् यच्छ भव्यम् पुरामृतत्वस्येषानः यदन्नेनातिरोहति वेदापानस्य महिमा अथो चायागश्च पूरुषः मृतं त्रिपादुर्ध्वषः पादोः श्रेहाभवा पुनः ततो विश्वं विक्रामतनाशने अपि रपायत विराजो अधिपुरुषः स जातो अत्यविच्यता पश्चात् भूमिमतो पुरः

तथा लोकाम् अकल्पयन् वेदामेकम् पुरुषम् मातम् आदित्यमर्णम् तमसस्तु पाले सर्वाणि रूपाणि विचिद्यतीरः नामानि कृत्वा दिनयनास्ते राता पुरस्तादिते यत्र पूर्वे साक्षा सन्ति देवाः अद्य सम्भो तत्पुरुषस्य विश्वमाचारमग्रे वे आहमेतम् पुरुषम् मातम् आदित्यवर्णम् तम सत्परस्तात् तमेवम् विद्याह्न मृत इह भवति नान्यक्पन्ता प्रजापतिष्ठरति गन्धे अङ्गः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति यस्वम्नो विद्या तस्य एव असन्न